किंतु अस्माकं वचनं श्रोतव्यमिति जनानां मनसि नास्ति. वयं यदि गच्छामः दक्षिणां यच्छन्ति अस्माभिः उक्तम् आचरणे आनेतव्यमिति नास्ति, तेषाम् इच्छा नास्ति. सर्वत्र अहं पश्यन्नस्मि एतत्. अत एव अस्माकं सम्प्रदाये इदानीं वयं स्मः, सर्वे सामान्यतः अहं पश्यन्नस्मि दरिद्रः कोऽपि नास्ति सन्यासी, सर्वे श्रीमन्तः सन्ति, अथवा मध्यमस्तरे तु सर्वे सन्ति इति वक्तुं शक्यते. कष्टे न कोऽपि अस्ति सन्यासी, अद्वैतपरम्परायां भारतसन्यासी सामान्यतः. अतः किम् अत्र अहं वयं ज्ञातुं शक्नुमः, किम् इदं सर्वत्र वयं पश्यामश्चेत्, अहं तु एकत्र प्रवासं करोमि, एकं ग्रामं वा नगरं वा गच्छामि चेत् मम अपेक्षा का इत्युक्ते, प्रत्यागमनसन्दर्भे मासं वा अथवा इतोपि अधिकं वा यावत् कालं यापयितुं कियद्धनम् अपेक्षितं तावत् धनं भवेदेव. तद्धनं केन प्रकारेण? वेदान्तप्रवचनद्वारा. अस्मिन् ग्रामे वेदान्तप्रवचनं भवेत् अथवा कोऽपि धार्मिकः कार्यक्रमः भवेत्, प्रत्यागमनसन्दर्भे एतद् भवेत्. एवमेव अस्माकं जीवनं चलति इति कारणतः अस्माकं वचने तत्र श्रद्धा स्थापयितुं लोकाः न इच्छन्ति इति भाति सर्वत्र जनानां वार्तां शृण्मः अथवा तेषां सम्भाषणं पश्यामश्चेत् एवं भाति सर्वत्र हिन्दीभाषया वदन्ति. अयम् एकः विषयः. अपरः विषयः भगवत्पादानां वचनम् अस्मिन् सन्दर्भे स्मरामि चेत् एकैकोऽपि सन्न्यासी अस्माकं परम्परायां मामपि वदेत् भगवत्पादैः चट्पटपञ्चरिकास्तोत्रे एकः श्लोकः उपदिशति. अखिलो मुण्डी लुञ्छितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि जल पश्यति मूढः उदरनिमित्तं बहुकृतवेषः इति उपदेशः दत्तः. किं भगवत्पादः माम् उद्दिश्य वयम् एनम् उपदेशं दत्तवन्तः इति अपि अहम् अवलोकनं प्रतिक्षणं कुर्याम्. अवश्यं शीघ्रम् अस्माकं समाजे अस्माकं विषये श्रद्धा करोति, अस्माकं वचनं शृणोति, बङ्गाले परिवर्तनम् अवश्यं भवितुं अर्हति. इदानीम् उदाहरणार्थम् अस्माकं प्रणचैतन्यपुरे स्वामिनः अगर्तला मध्ये आश्रमं तत्र कृत्वा बहु सम्यक् कार्यं कुर्वाणः सन्ति. विद्यालयेषु संस्कारविषयस्सन्ति, ग्रन्थमध्ये तत् प्रचारं कुर्वन्ति आश्रमे, भगवद्गीताद्वारा वा केनापि द्वारा भवतु कुर्वन्तस्सन्ति. किन्तु अन्ये केऽपि सन्न्यासिनः नै वचेतुमपि स्वामिनः तत्र कुर्वन्तस्सन्ति, वयमपि गच्छामः तैः सह मिलामः, तैः सह वयमपि तत्र कार्यं कुर्मः, नो चेत् केवलं केवलं भवति स्वस्थमानपरिस्थितौ केवलम् एकेन करणं तु न शक्यते. अतः मिलित्वा कुर्मः, वयं गच्छामः, खर्च व्ययः अस्माभिः वर्य किम् अस्माकं न्यूनता अस्ति. जनाः यच्छन्ति परमात्मनः कृपया, अस्माकं तु धनं तु लभ्यते एव तत्र. तत् वेदान्तप्रचारार्थं, वेदान्तप्रचारं नाम वेदान्तविचारं श्रावयितुम् अहं विनियोगं करोमि इति अस्मान् सन्न्यासिनमध्ये यदि निर्णयः भवेत् अवश्यं व्यत्यासः भवेत् एव. तदर्थं सन्न्यासिनः वयं सिद्धाः यदि न भवेम
इतोमि द्विगुणितम् द्विगुणिता संख्या अस्माकं भवत्येरपि एतस्य समस्या इति एवं तिष्ठति एवं तिष्ठति अत्र कोऽपि सन्देहः नास्ति ईशानभागे यदा अहं प्रवासमिदं कृतवान् सर्वे नतमस्तकाः सन्तः प्रार्थना कृतवन्तः भवन्तः पुनः पुनः आगच्छन्त्वत्र वयं श्रोतुमिच्छामः ज्ञातुमिच्छामः अस्माकं परिस्थितिः एवमस्ति अत्र इति सर्वत्र सर्वेषु राज्येषु मया नैव अहं तु सुदूरात् आगतवान् अस्मि अनन्त वारं वारम् एवं बै रोड् कार्यानेन आगमनं तु महति क्लेशाय भवति समयः महान् अपेक्षितः अनन्त मम परिवारः भवति एकत्र वासः करणीयः पूजा करणीया व्ययः भवति सर्वं भवति क्लेशः भवति अपि अहम् एव चिन्तयामि अस्माकं सन्न्यासिनः भवत्सन्ति तेषु सौवनस्य भावेन समनस्का केचन सन्ति अहं तानपि यस्मिन् विषये बोधयामि परस्परं वयं विचारं कुर्मः एवं कर्तुं शक्यते वा चिन्तनं कुर्मः उदाहरणार्थम् ईशान्यभागे सप्तराज्यानि सन्ति सप्तराज्यानि सन्ति भवतां किं कार्यम् इत्युक्ते सन्न्यासिनः यदा आगच्छन्ति भवतां प्रदेशं जनाः मिलेयुः सन्न्यासी किं वदति इति श्रुणुयुः जीवने आचरणे आनेयुः एतावदेव भवताम् उत्तरदायित्वं सन्न्यासी कथम् अत्र आगच्छेत् इत्युक्ते स्वव्ययेन आगच्छेत् मासं यावत् अत्रैव तिष्ठेत् एकस्मिन् राज्ये वयं तु निरन्तरम् एवं गणं कृत्वा आगच्छामः वर्ष संवत्सरपूर्णं संवत्सरः अयं कार्यक्रमः भवेत् एवं केषुचित् वर्षेषु संवत्सरेषु वयं यदि कर्तव्यं कुर्मः ईशान्यप्रदेशे अपि अवश्यं परिवर्तनं भवेदेव इति मम विश्वासः अस्ति एतावत् कार्यं कर्तुं सप्तराज्येषु कर्तुं केचन अत्र भवन्ति चेत् पर्याप्तं भवति उदाहरणार्थं सप्तति वा द्विसप्तति वा सन्न्यासिनं वयं कुर्मः चेत् एकमासः अधिकं नास्ति मम तु कर्तव्यम् एकमासः अनन्तरं भवन्तः आगच्छन् अनन्तरं ते आगच्छन् अनन्तरं अन्ये आगच्छति किन्तु आहत्य वर्षम् आवर्षं निरन्तरम् अत्र भवेत् भवतां कोऽपि क्लेशः नास्ति यदि प्रतिमासं कोऽपि आगच्छति चेत् वयं कुतः व्ययं कुर्मः नैव व्ययं वयम् अनन्तरम् एकादशमासान् यावत् वयम् अस्माकं प्रदेशे प्रवासं कुर्मः तत्र सम्पादनं भवति यत् सर्वं भवति कृतस्य सम्पादनस्य व्ययः अत्र आगत्य करणीयः यतः अत्र आवश्यकता अस्ति यत्र आवश्यकता विशेषतः नास्ति तत्रैव वयं संलग्नाः भवेत् चेत् किमेव अस्ति परिस्थितिः भवति अहं प्रयत्नं करोमि अहं तु वारं वारं न आगच्छेयं किन्तु अहमपि सदा इतः परं एकम् अंशम् अत्र वा निराकरणं दातुम् अहं पूर्णं प्रयत्नं करोमि किन्तु वयं मिलित्वा कर्तुं शक्यते इति भाति अहं प्रयत्नं करोमि इति उक्तवान् ते सर्वे सन्तुष्टाः अस्तु अत्र समीचीनं वयं कुर्मः अवकाशं यच्छन्तु इति उक्तवान् एवमेव सर्वत्र बङ्गालदेशे बङ्गदेशे एकस्मिन् कालखण्डे वङ्गदेशे कियन्तः श्रेष्ठः विद्वांसः न्यायशास्त्रे वा भवतु अथवा वेदान्ते वा भवतु सर्वशास्त्रेषु श्रेष्ठः विद्वांसः गौडदेशीयः इत्येव अत्यन्तं प्रसिद्धः गौडपादानां नाम गौडपादः इत्येव अस्ति तादृशः प्रदेशः एव प्रदेशः किन्तु अद्यत्वे एवमस्ति परिस्थितिः अतः तदर्थम् अस्माभिः प्रमुखं तु कारणं मम अभिप्रायानुसारेण यदि एकवारं सन्न्यासिषु अस्मासु परिवर्तनं किञ्चित् भवेत् अवश्यं समाजे परिवर्तनं भवत्येव तथा तेषां श्रद्धा अस्ति सर्वकारः कीदृशो वा भवतु जनानां तु अत्रापि इदानीमपि सन्न्यासनादिषु श्रद्धा अस्ति श्रद्धा अस्ति एव किन्तु अस्माभिः तदर्थं व्यवहारः कर्तव्यः ते किं कुर्वन्ति सामान्यतः इदानीं केरळेषु सर्वत्र तेषां तु पूर्वम् आसन् सर्वकारादस्तु अस्माकं विषये किं सः पश्यतु सः स्वयं किमपि नास्ति एवम् एतदर्थं सः वेदं कृतवान् इत्यादि इत्यादि बोधयन्ति
यहाँ पश्यन्ति यहाँ एवं स्यात् प्रायः इत्येव चिन्तयन्ति किन्तु अस्माकं सा अपेक्षा नास्त्येव इति यदि वयं दर्शयामः अस्माकं जीवनद्वारा अनन्तरं कथनमपि भगवत्पादः किम् उक्तवन्तः इत्येव कथयामश्चेत् भगवत्पादविषये श्रद्धा अस्ति तेषां वचने शक्तिरपि अस्ति किन्तु वयं वक्तुमेव न सिद्धः यथा इदानीं भवति उक्तं कथा भागवतकथा भवतु समीचीनमेव रामायणकथा भवतु अत्यन्तं समीचीनमेव किन्तु रामायणकथा कथनसन्दर्भे वा भगवद्कथनासन्दर्भे वा तत्र भगवत्पादाः यद् उपदेशान् उपदिष्टवन्तः उपदेशं योजयितुं शक्नुमः खलु न कोऽपि अस्माकं मध्ये योजयति केवलं भगवत् भागवतविषये कथयति इयं परिस्थितिः किञ्चित् यदि व्यत्यस्ता स्यात् अवश्यं वयं शीघ्रम् आनेतुं शक्नुमः परिवर्तनम् आनेतुं शक्नुमः इति भाति मुख्यरूपेण अस्माकम् इदानीं सन्यासिनां मध्येपि किं भवति इदानीम् अहम् अत्र आगच्छामि चिन्तयतु आगतवान् आगतवती मम अपेक्षा अत्र प्रवेशसन्दर्भे एव मम तु भवतां पक्षतः सर्वव्यवस्था स्वागतार्थं तत्सर्वं टी वी मध्ये आगच्छेत् एवम् आगमनसन्दर्भे स्वागतं सर्वम् आगतम् इत्यादि इयम् अपेक्षा कुत्र करणीया आवश्यकं निश्चितं निर्नमस्कारः इति वडबालानां पठनं सन्यासिनां जीवनं निश्चितं निर्नमस्कारः एवम् अस्माकं परम्परा अस्ति अतः किमपि स्मृत्य सन्यासिनम् आश्रमं गन्तव्यं चेदपि अस्माकं तु गौरवं भवेत् इयं भावना इदानीं सन्यासिनां मध्ये अस्माकं भवति किञ्चित् अस्माभिः परिवर्तनं कल्प्यते वयं गौरवं रक्षयामः सम्प्रदायं रक्षयामः समीचीनमेव किन्तु लौकिकानां मध्ये यावदावश्यकं तावदेव रक्षयामः तत्रापि अधिकं भवति चेत् प्रयोजनं भवति जनानां श्रद्धा तु दूरगच्छति इदानीं भारत तिष्ठति यावदावश्यकं तावदत्रापि यद् लौकिकानां संस्कारादयः अतः किञ्चित् सर्वम् एतद् सम्प्रदायः आगतं तत् सर्वं करणीयं भवति कुर्मः किन्तु अन्तर्गत्वा अस्माकं लक्ष्यं किं स्यात् सन्यासीधर्मः अपि न गच्छेत् जनानां संस्कारः एवं उभयथापि अस्माभिः चिन्तयति सन्यासीधर्मं परित्यज्य जनानां गौरवं भवतु इति वयं यावद्वाकमश्चेत् प्रयोजनं भवति इति इदानीं वर्तमानकाले तथा दृश्यते तेषाम् उपरि वयम् आरोपयामः एतत् करोतु एतत् करोतु सन्यासी आगच्छति पीठाधिपति आगच्छति मठाधीश आगच्छति एवं सर्वं प्रचलति इदानीम् अनेच अहं हरिद्वारे यदा आसम् रामः मास्तु हरिद्वारे एकस्मिन् आश्रमे अहं वासं करोमि स्वामिनः जानन्ति किमपि स्वामिनः जानन्ति तत्र सन्यासमार्गं सर्वं कृतवन्तः अन्ते वार्तालापसन्दर्भे तैः उक्तं अहं तु तत्र मासं यावत् आवासं कृतवान् सामर्थ्यं षड्विंशत्यादि अस्मा कर्तव्यम् अस्ति अवकाशं दत्तवन्तः इति कारणतः किञ्चित् दक्षिणां भवन्तः अहं दातुं तु अस्माकं कार्यकर्तृसमक्षे सूचितवान् ते तु समर्पितं ददामि न स्वीकृतं नैव न स्वीकरोमि इति प्रति पुनः अहमेव साक्षात् उक्तवान् स्वीकृत्वा अहं मासं यावदत्र उचित्वा विद्युद्व्ययः भवति जलस्य व्ययः भवति सर्वं भवत्येव अतः अवश्यं भवतु स्वीकृतं नैव स्वीकृतं मम सन्तोषः भवतः अत्र मासं उक्तवती एकं वाक्यम् उक्तवती स्वामीजी आदेश्ये अमरा खण्ड मुझे कभी कभी ऐसा मन में आता है कि भंडार के लिए जो खर्चा होता है उसके अलावा वो धन तो गंगा जी के पास तो डाले तो वो तो पुण्य मिलेगा यहाँ तो पुण्य भी नहीं है किंतु खर्चा पर करना करना ही होता है मैं ही बोलता हूँ तो हमारे बीच में आप कैसा होता है ऐसा होता है इसलिए मैं तो आला बाहर करने के लिए मैं नहीं चाहता किंतु मेरा मन
दुख है कुछ क्या करना है सोचना है एवं अतप्रते एवं अस्ति संप्रदायः इदानीं धने सत्यपि अस्माकं मध्ये किन्तु समाजः पश्यति जनाः पश्यन्ति भण्डार नाम्ना किं किं प्रचलति किं कुर्वन्ति अस्माकम् अस्माकं समीपे पृच्छन्ति अस्माकं हस्तात् धनं गच्छति तद्धनं कथं व्ययं कुर्वन्ति सर्वं पश्यन्ति खलु पुनः वयम् उपदेशं कुर्मश्चेत् श्रोतुं कः सिद्धः भवति अरे स्वामी जी ऐसा है हम क्या करें अवश्य कथयन्ति एवमपि परिस्थितिः तत्र अस्ति तदर्थं न सर्वत्र अस्ति इति वक्तव्यं दक्षिणदेशे अपि किलप्रकारेण अस्ति अतः अस्माभिः समये सम्भूय किञ्चित् विशेषरूपेण तत्र हि समाजे तैरुक्तं पुनः भगवत्पादानां काले अस्माकं समाजः यथा आसीत् शिवयोः श्रेष्ठः विष्णुयोः श्रेष्ठः दुर्गायोः श्रेष्ठः सूर्यः श्रेष्ठः एतत् शङ्करजय विजय दिग्विजय अथवा अन्यत्र इतिहासे पश्यामः शृणुमः पठामः यत् इयमेव परिस्थितिः अद्यापि अस्ति खलु अद्यापि समाजे अस्ति कालं किं वयं अस्माभिः पुनः धार्मिकक्षेत्रेषु यदि स्वच्छता अथवा स्पष्टः अभिप्रायः यदि आगच्छेत् अस्माकं तत्र धारणा अस्ति अवश्यं हि अध्यात्मसूत्रं भवेत् अध्यात्मसूत्रद्वारा अध्यात्मप्रकाशद्वारा धार्मिककार्यक्रमः यदि भवति तदा इयं परिस्थितिः नायाति न हि चेत् अवश्यम् अयं जगडकलः भवत्येव भवति कारणं किं द्वैतभावे अवश्यं भगवत्पादाभाष्ये कथयन्ति खलु यत्र द्वैतभावः भवति रागद्वेषादयः अवश्यं भवत्येव भगवत्पादनं कण्ठोत्तमं वचनम् अतः अस्माभिः समाजे अत्युत्तमा भावना यदि आगच्छेत् अस्ति मनसि अवश्यमस्माभिः अद्वैतस्य प्रतिपादनम् अद्वैतस्य विशेषतः तत्त्वबोधनं निरन्तरं करणीयं सामान्यसमये अनेकसामान्यानां साक्षात् प्रकरणग्रन्थं वा अथवा भाष्यग्रन्थं वा कथयितुं न शक्यते तेषां सामर्थ्यं न भवति किन्तु तदर्थमेव भगवत्पादः स्तोत्राणि लिखितवन्तः अस्माभिः स्तोत्राणि भवन्तः पठन्तु भवतां प्रयोजनं भवति धनम् आगच्छति पारायणकरणेन रोगहर्तुं पृच्छति अथवा मनश्शान्तिः भवति अवश्यं भवत्यपि एवं कुर्वन्तु इति कथने सर्वे कुर्वन्ति तद्वारा अस्माभिः मन्दगत्या विचारः बोधनीयः अद्वैतवेदान्तः बोधनीयः इदानीं भारिमीडियस्मध्ये अस्ति दश उपनिषदां सारः खलु दश उपनिषदां सारः तद् आनन्देन गायन्तः ग्रामे सामान्यमहिलापि तदवसरणं करोति भाष्यपङ्क्तिं पठतु इत्युक्ते न शक्यते प्रकरणग्रन्थश्लोकान् पठ न पठति किन्तु स्तोत्रं पठतु इत्युक्ते अवश्यं प्रतिरोहम् अस्माकं कर्णाटके वयं सौन्दर्यहरिं पाठितवन्तः एवं श्रद्धया इदानीं पठन्तः सन्ति कारणं किं तेषां फलं प्राप्तं वयं तु तृतीयचतुर्थस्तरे किं कृतवन्तः सौन्दर्यहर्या भगवत्पादः कथं वेदान्तविचारम् उक्तवन्तः इति वयं बोधयन्तः आगतः तद् श्रोतुं सिद्धः तदेव आरम्भे एव वेदान्तविचारं वयं वदामः चेत् श्रोतुं न सिद्धः एवं क्रमेण इदानीं समाजे अस्माभिः परिवर्तनं करणीयं भवेत् तदर्थं वयं सन्यासिनः पूर्णरूपेण यदि सिद्धाः भवेम अवश्यम् एतद् भवेदेव तद्दृष्ट्या किञ्चित् चिन्तनम् अपेक्षितं भवति अयं वेदः अतः कालः एवम् अतिशीघ्रेण गच्छति वयं सर्वे जानीमः किं सन्यासं वयं कालेन सह गच्छामः अथवा सन्यासित्वं रक्षयितुं यः कोऽपि कालः आगच्छतु वयं बद्धाः स्मः इति विषये तेन सह जनाः अस्मिन् काले कथं सन्ति यतः अस्मिन् काले अस्माकं विचारं कथं वक्तुं शक्नुमः इति किञ्चित् कथने किञ्चित् व्यत्यासं करणीयं भवेत् तदपि चिन्तनीयम् उदाहरणार्थं भगवत्पादानां
उपदेश में हम उसको आने आए तस्मिन काले क्यों वेदाहन आसन आसन वेदानां व्याख्यानानि नासन आसन भगवद्गीतायाः व्याख्यानं नासीत् आसीत् भगवत्पादाय वदन्ति एवं व्याख्यानानि परस्परं विरुद्धानि व्याख्यानानि बहूनि दृष्ट्वा एव अहं संक्षेपतो विवरणं दास्यामि इति भगवत्पादः कथयति एवमेव इदानीमपि जनानां मनसि नानाविचारान् बोधितवन्तः अतः अत्र परिवर्तनम् आनेतुं भगवत्पादः यथा सरलेन विधानेन अनच्च युक्त्या श्रुतिसम्मता या युक्तिः तया युक्त्या श्रुत्यर्थम् एवं तत्र विवृतवन्तः अद्यापि कोऽपि भाष्यं पठितुं न कृतमस्तकः भवति सः अन्यपन्थीयः स्यात् अन्यसम्प्रदायस्थः स्यात् तथापि भाष्यशैली या अस्ति तद्दृष्ट्वा नमस्तकः भवति एवमेव अस्माभिः अद्यत्वे भाष्यवाक्यं जनानां पुरतः कथं वक्तव्यं भाष्यसम्प्रदायम् अपरित्यज्य भाष्यभागं कथं वयं वक्तुं शक्नुमः उदाहरणार्थं युवकानां विषयः वर्तमानकाले युवकाः किमिच्छन्ति साम्प्रदायिक उपन्यासं वयं घण्टां यावत् वयं यच्छामः चेत् श्रोतुं कोऽपि न सिद्धः भवति आसक्तिरेव नास्ति तदेव स्क्रीन् उपयोगं कृत्वा लेप्टाप् मध्ये किञ्चित् चित्रं वेदस्वरं कृत्वा कानिचन वाक्यानि दर्शयित्वा बोधयामः समीचीनम् इति कथयति सः तस्य भावः तादृशकालः आगतः च अतः अस्माभिः वेदान्तविचारं यदि बोधयामः जनान् किञ्चित् आधुनिक साधनानि किञ्चित् स्वीकृत्य जनान् दृष्टि युवकानां दृष्टि किञ्चित् साम्प्रदायिकविचारान् वयं बोधयामः शीघ्रं करणीयं वयं प्रयोगं कुर्वन्तः स्मः अन्यच्च उत्पादानां भाष्ये आधुनिकविज्ञानम् इति वयं कथयामः सैन्स् इति कथयन्ति कुत्र कथम् अस्ति इति किञ्चित् वयं वदामश्चेत् अवश्यं तरुणाः अस्माकं पृष्टः वयं तु प्रयोगं कृतवन्तः कर्णाटके मनसः विषये भगवत्पादे किमुक्तं छान्दोग्योपनिषदि अथवा अन्यत्र इति अस्माभिः सङ्कृत्य अस्माकं महतया विद्वांसः अनन्तरं वयं उक्तवन्तः मोडर्न् सैन्स् मनसः विषये किमुक्तमिति एते मेडिकल् जनाः मेडिकल् सैन्स् ये पठितवन्तः डाक्टर् सैकाट्रिस्ट् सैकालजिस्ट् ये सर्वे ते सर्वे उक्तवन्तः अन्तर्गत किम् आयातम् ते कथयन्ति ओहो वयं चेत् न जानीमेव अद्य तु अद्यापि अस्माकम् एतादृशं शोधनम् अस्माभिः न कृतं भवत्वं एव उक्तवन्तो वा इति चकितः अनन्तरम् इदानीं के सर्वे एवं भगवत्पादविचाराः इतः प्रभुत्व कुत्र अस्ति सन्ति भवन्तः कथयन्तु इति अत्यन्तम् उत्सुकाः सन्ति एवं भाष्येषु कुत्र कुत्र आन्तरमयं प्राणविषये उक्तवन्तः प्राणविषये इदानीम् आधुनिकविज्ञानेपि भगवत्पादे यथा तत्र दर्शितं नास्ति एव एकदृशचिन्तनमेव नास्ति नास्ति तथैव इदानीम् अयोध्यां मरणविषये अस्माकं अस्माकं तत्र स्वारस्यमेव नास्ति यतो हि जन्ममरणं मूलं द्रष्टुं